एतावता यत् हितं तत् वामकोत्तरतन्त्रानुसारी सर्वेषामेव चक्राणाम् अभिधानानि सन्ति। त्रैलोक्यमोहनम् आरभ्य सर्वानन्दमयचक्र पर्यन्तम् एतद् बाह्यगतम् इति चतुर्दशाचक्रस्य अष्टदलपदं समालिके। तथा ये अस्य अर्थान्तरोहे काचित्सु मातृकासु पाठभेदम् अधिकृत्य अस्य अर्थान्तरः अग्रे ऊह्यते टिप्पण्या। तस्माकं कृते आवश्यकं नास्ति। सर्वादौ अस्माभिः किमधीतं श्रीचक्रस्य नित्यारूपेण सृष्टिक्रमः, तदनन्तरं पंचभूतानां पंचदश गुणात्मकत्वम् और तेषु महात्रिपुरसुन्दर्याः अनुगतिः, षोडश नित्यानाम् विधानानि, देव्याः सूक्ष्मशरीरस्य चक्रात्मकविग्रहस्य लेखनप्रकारः, तस्य माहात्म्यम् और तस्य ये महात्म्यं केवलम् अत्र धारणा और दर्शनेन एव चक्रस्य भवति। और यत्र सर्वरक्षाकरं परप्रयुक्त दुष्टविचारादिबाधानां निवर्तकत्वं तद्भवति न्यासेन। स्वशरीरे चक्रस्य तत्तन्यासस्थानेषु चिन्तनं विधाय भवति न्यासः। न्यासेन एवं भवति। अथात इति सूत्रेण सूत्र सप्तदशकेन पुनरपि प्रकारान्तरेण चक्रराजविन्यासमाह। अथात संप्रवक्ष्यामि त्रिपुरा चक्रमन्यथा तदर्थं दीर्घुरीत त्रिहस्तं मण्डलोत्तमम्। इदानीं मण्डलोपरि चक्रस्य लेखनं स्थापनत्यादिकं कथं कथं क्रियते तत्र त्रिहस्तशब्देन समानं त्रिय अवयव अवयवगता मात्रम् उच्यते। दैर्घ्यम, उच्चम, उच्चता, दैर्घ्यम और विस्तारः तत्सर्वं त्रिहस्तपरिमितं स्यात्। चक्रस्य लेखनं पुरा केवलं सृष्टिक्रमेण चक्रस्य लेखनम् उक्तमासीत्। इदानीं चक्रराजविन्यासाय स्वीकृतक्षेत्रम् उच्यते। त्रिहस्तं मण्डलं चक्रराज विन्यासाय यत्र विन्यासस्थान तत्र लेखनादिकं क्रियते तत्कृते त्रिहस्तपरिमितं तस्य दैर्घ्यादिकम् अपेक्षते। अस्य कार्याप्रतीयेन कर्णिका चक्रलाञ्छिता। अस्य तस्य सम्पूर्णं दैर्घ्यं त्रिधा विभज्य तृतीयो भागः तस्मिन् कर्णिका क्रियते चक्रलाञ्छिता। द्वितीयेन चतुरस्रम् अर्थादागे कर्णिका, तदनन्तरं पदमद्वयं, द्वितीयेन चतुरस्रं ब्रह्मसूत्रं दत्वा कर्णिका भूमिमध्यतः याम्य सौम्यायतं दद्यात् तत्रस्थं सूत्रसप्तकं। सूत्रे एवं रेखा ऋजुरेखां दत्वा तस्य विभागाः भवन्ति। तत्र ब्रह्मसूत्रं पुरा दत्वा प्राक् प्रत्याग आयत्तं मध्यो निहितं सूत्रं। मध्ये यत् वर्तते रेखाद्वयं तस्य नाम ब्रह्मसूत्रम्। तस्य प्रथमम् आरभ्य और रेखायाः अग्रे तत्र विभागानि क्रियन्ते। उपरिष्टादपि अधस्तादपि तत्र याम्य सौम्यायतं। याम्य नाम दक्षिणभागे और उत्तरभागे तत्रस्थं सूत्रसप्तकम्। उभय पार्श्वयोः एक सप्तकसूत्रं सप्तसूत्राणि तत्र लिख्यन्ते। तुरीयसूत्रं ततो लुप्यात् मध्यांशः स्यात् विभागशः। तत्र तुरीयं चतुर्थं सूत्रं तत्र लुप्यात् तस्य लोपं कुर्यात्। तृतीय पंचमा नाग भवति। सप्तमा अष्टवा नाग अष्टवति सप्तवा अष्टमा भाग नागः अष्ट भवति सप्तवा। दिवाकर जी प्रणम्यन्ति स्वामी चरण जी। नागः अष्ट भवति सप्तवा। नागः अष्ट भवति अष्ट जी। चतुर्थं लुप्यात् मध्यांशस्य भागद्वयं कृत्वा तृतीय पंचम नागभूपांशौ त्र्यंश भूपः
भूपः चतुर्दश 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 द्व्यंशवर्जितौ तस्य अंशद्वयं वर्जयित्वा एतान् विभागं कुर्यात् तच्चक्रराजविन्यासाय स्वीकृतस्य त्रियवस्य क्षेत्रस्य प्राग प्रत्यागत अवलम्बनेन प्रथमं सूत्रं प्रथमं निधाय अर्धेन तस्य अंकितं तस्य मध्ये मत्स्ययुग्मं दिशोः अमलधीः कीनाशवित्तेशयो कीनाशः इन्द्रः वित्तेशः विद्वेषः भवति कुबेरः तेषां दिशो अमलधीः मत्स्ययुगं कुर्यात् ताभ्यां सूत्रम् अभिप्रसार्य चतुरः कोणा सतो लाञ्छयेत् क्षेत्रं स्यात् चतुरस्रं मत् जनेदन्यानि कुण्डान्यपि इत्यभियुक्तयुक्त्या स्थित्या समचतुरस्र उत्पादनानन्तरं त्रिभागीकृते क्षेत्रे मध्यतः करणावृत्तं विरच्य तत्र दक्षिण उत्तर आयतं समकोष्ठं सूत्रसप्तकं पूर्वादिक्रमेण दद्यात् इति तुरीयसूत्रं प्रसृतेषु सप्तषु सूत्रेषु मध्ये पूर्वश्चतुर्थसूत्रं लुप्यात् मार्जयेत् मध्यांशस्य द्विभागशः तुरीयसूत्रमार्जने कृते मध्यमकोष्ठद्वयस्य एकभागः भवति आदौ एक रेखा दीयते तस्य रेखायां विभागाः क्रियन्ते चतुर्दश उपरि 10 सप्त उपरि सप्ताधाः तत्र मध्यभागे ब्रह्मसूत्रं सूत्रद्वयं कृत्वा तदनन्तरं तेषां तुरीयचतुर्थसूत्रस्य मार्जनं क्रियते मध्यतः कोष्ठस्य भागद्वयं भवति कोष्ठद्वयम् एकभागो भवति अर्थात् एक कोष्ठद्वयोः अन्तर्वर्ती रेखा लुप्यते प्रमृज्यते पुनरपि मध्यभागस्य किञ्चित् विकासम् आह तदनन्तरं मध्यभाग तृतीय पंचम नागभूपांश अष्टांश षोडश इत्यादीनां द्व्यंशवर्जितः अंशद्वयं विहाय तत्र अग्रे तस्य प्रसारः क्रियते कुर्यादिति अध्याहार्यम् अयमर्थः अष्टधा षोडशा च विभक्तौ तृतीयपञ्चमौ भागौ एकेन अंशेन किञ्चित् ह्रस्वीकुर्यात् षोडशा तृतीयपञ्चमभागे भावेन किञ्चित् न्यूनं क्रियात् न्यूनं नाम अग्रभागः तस्य लुप्यात् तेन मानेन परित्यक्तंशद्वयेन मध्यमाभागवर्जिततुरीयसूत्रम् एकीकृत्य मध्यमः कोष्ठं पुनश्च विवर्धयेत् पुनरपि तस्य विकासं कुर्यात् तृतीयपञ्चमो भागो किञ्चित् विकसितौ कुर्यात् इति अर्थात् आयात तृतीयस्य इति अर्धपद्यं पूर्वतः पश्चिमाग्रं त्र्यश्रम् पूर्वादिदिक्षु यत् त्र्यश्रं निर्मीयते पूर्वादिदिक्षु त्र्यश्रं भवति एकस्तु भविष्यति न्युब्जम् अपरः तत्र येषां पर्यायः उपरि प्रोक्तम् अग्निः और यूनिः शिवः यूनिः तृतीयस्य इति अन्येन अन्वितो अन्त्यशब्दः पर्यन्तवचनम् आपञ्चमादधस्थानां त्रयाणां चान्ततो नयेत् पञ्चमात् उपरि गणयित्वा 1 2 3 4 5 पञ्चमात् अधस्थानां त्रयाणां च अन्ततो नयेत् भौमै प्राथमिके सूत्रे प्रथमे भौमः अर्थात् चतुरस्र सूत्रन्द्वयं च त्र्यस्राणि एव भवन्ति षट् चतुर्दशारं महादेवी दशारं चात्र सिद्ध्यते एवं चतुर्दशारं सिद्ध्यति तस्य अभ्यन्तरे दशारद्वयमपि सिद्ध्यते द्वितीयस्य चाद्यस्य चेति एताभ्याम् अन्तःशब्दसमीपवचनम् अस्य अभ्यन्तरे न किन्तु सन्निकटम् आस्फालनीयसूत्रमर्मानुगुणस्थान इत्यर्थः ये स्फालिक सूत्रेण आस्फालनं तत्र सूत्रे अग्रे किमपि खटिका इत्यादिकम् आदाय सूत्रस्य आस्फालनीयसूत्रमर्मानुगुणस्थानं ब्रह्मस्थाने एकभागीकृत्य महामध्यगोष्ठस्य पुनः विकासरूपस्य प्रतिष्ठस्य पश्चिमतः परित्यक्त महास्त्र्यश्रात् बहिर्यवैकमात्रे तो एक यवमात्रं तस्य परित्यज्यते अर्थात् प्रलुप्यते अयम प्रसृतेषु सप्तसूत्रेषु मध्ये पूर्व तृतीय द्वितीय पूर्वस्यां दिशि पूर्वसूत्रस्य
तृतीयस्य द्वितीय और प्रथम सूत्राणां त्रयाणाम् अन्तरेषु सूत्राणि आबध्य ब्रह्मसूत्र मध्यमसूत्रस्य पश्चिम अग्र भ्रमरेखायां तदनन्तरस्थ सप्तमसूत्र महाभागे महोपह्वर ब्रह्मस्थाने ब्रह्महोपह्वर बिन्दुस्थाने च सूत्रद्वयाग्राणि भवन्ति तथा प्रसारये। आपञ्चम इत्यर्धपद्यं पश्चिमतः पूर्वाग्रं त्र्यस्रत्रयम् अयमर्थः प्रसृतेषु सूत्रेषु मध्ये पूर्वतः पञ्चमसूत्रमारभ्य मध्यतः पूर्वास्यां दिशि 1 2 3 4 पञ्चमसूत्रम् आरभ्य पश्चिमतो अवस्थितानां त्रयाणां सूत्राणां पूर्वदलेषु सूत्राणि आबध्य ब्रह्मसूत्र प्रागग्रभ्रमरेखाया तदनन्तरस्थ प्रथमसूत्रमध्यभागे तदनन्तरस्थ तृतीयसूत्रमध्यभागे च सूत्राग्राणि भवन्ति तथा प्रसारये। एवं कृते त्रयस्रषटकं सम्पद्यते। त्रयस्रषटकम् अर्थात् कति भवन्ति? 18 न षटकं त्रयस्रषटकं त्रिकोणषटकं सम्पद्यते। आद्याशक्तिराद्यं बह्निपुरं च कर्णिकाभ्रमसंश्लेषीति चक्रराजस्य इयं महोपनिषत्। आद्याशक्तिराद्यं बह्निपुरं च कर्णिकाभ्रमसंश्लेषी आद्यम शक्ति ये अधोमुखत्रिकोणः कर्णिकाभ्रमसंश्लेषी चक्रराजस्य ये महोपनिषत् अर्थात् मद्गुह्यं रहस्यं भवति। शक्त्या शक्ति क्रमेऽप्येवं द्रष्टव्यं। शक्त्या शक्तिमारभ्य एवं सिद्ध्यति देवेशि सर्वचक्रं मनोहरम्। एवं श्रीचक्रं मनोहरं चक्रं सिद्ध्यति तत्शक्तिपञ्चकं सृष्ट्वा लयेन अग्निचतुष्टय शक्तिपञ्चकम् अधोमुख ऊर्ध्वमुख शक्तिपञ्चक शिव ऊर्ध्वमुख अग्निचतुष्टयम् अधोमुख शक्तिपञ्चकम्। एवं शक्तिपञ्चकं सृष्ट्या लयेन अग्निचतुष्टयम्। सृष्टिक्रमे शक्तिपञ्चकम् और लयक्रमेण अग्निचतुष्टयम् और पंचशक्ति चतुर्वग्नि संयोगा चक्र संभव स्थिति कृत्ये पंचशक्ति चतुर्वग्नि संयोगा चक्र संभव तत्रैकम् अष्टकं देवी द्वे दशारे चतुर्दशा अस्मिन् एवं विधे निष्पादिते चक्रे किं भवति? द्वे दशारे चतुर्दश कोणं चतुर्दश दशद्वन्द्वम् अष्टाौ एकं महेश्वरी सृष्टिसंहार योगेन शक्तिस्थानान्यनुक्रमात् स्थितानि त्रिपुराचक्रे यावद्बोधात् भैरवो भवेत् यद्बोधात् भैरवो भवेत्। तो अष्टकम दशारे चतुर्दशम और चतुर्दश दशद्वन्द्वम् अष्टाौ एकम चतुर्दश दशद्वन्द्वम् महेश्वरी सृष्टिसंहार योगेन शक्तिस्थानान्यनुक्रमात् पंचशक्ति चतुर्वर्ण तत्रेकम अष्टकम देवी द्वे दशारे चतुर्दशे अष्टकम दशारद्वयम् और चतुर्दशार चक्रम भवति स्थितिक्रमः। चतुर्दशार चक्रम दशचारद्वन्द्वम् भवति स्थितिक्रमः। श्रीसंहार योगेन शक्तिस्थानान्यनुक्रमान् स्थितानि त्रिपुराचक्रे त्रिपुराचक्रे सृष्टिसंहार योगेन शक्तिस्थानानि अनुक्रमात् स्थितानि येन यस्य ज्ञानेन साधकः भैरव भावं प्राप्नोति। अर्थात भैरव सदृशः तो शिवतुल्यः जायते अत्र भैरवतुल्यः जायते। भैरवी तस्य हरिता अवस्था भवति। सर्वव्यापकत्वं तस्य सर्वनाम षट्त्रिंशत्तत्त्वेषु व्यापकत्वं आत्मनः तेन प्रत्यभिज्ञायते। बहिः पादद्वयं कुर्यात् षोडशगच्छदं बहिः पद्मद्वयं कुर्यात् पद्मद्वयं बहिः पद्मद्वयं कुर्यात् अष्ट षोडशगच्छदं तत्र एकं पद्मम् अष्टदलपद्मम् एकैव स्वीकृतं षोडशदलपद्मं द्वितीयं स्वीकृतं। तो अस्य अष्ट चतुर्दशारचक्रस्य बहिः अष्टदलपद्मं कुर्यात् लिखेत् और षोडशदलपद्मं लिखेत्। गुणवृत्तं ततः कुर्यात् गुणानि त्रिगुणात्मकं गुणवृत्तं त्रिवृत्तं
त्रिवृत्तं तथा कुर्यात् चतुरस्रं तथा बहिः चतुर्द्वारसमोपयुक्तमेवम् एवं स्यात् चक्रपट्टवम् वस्य स्थितिक्रमेण एवं यदि स्थण्डिलादौ लिख्यते तर्हि तु चक्रस्य एवं एवं लेखनप्रकारः वर्तते। जगदभरणलक्षणचिह्नाथः जगतः भकारेण भरण रकारेण रमण बकारेण वमनम् एवं जगतः सृष्टिस्थितिसंहारकृत् गुणवृत्तं गुणशब्द स्त्रित्वं लक्षयति। गुणशब्दः त्रि अर्थात गुणवृत्त नाम त्रिवृत्तम्। संस्थिता संस्थितात्र महाचक्रे महात्रिपुरसुन्दरी ऋणदेवी तथा सात्र पूज्यते साधकोत्तमैः। सा त्रिपुरसुन्दरी अस्मिन् महाचक्रे स्थिता साधकोत्तमैः यथा पूज्यते तत्शृणु। वर्गानुक्रमयोगेन देवताष्टकसंयुता अवर्गप्रथमो देवी वशिनी तत्र संस्थिता। इदानीं वशिन्यादियोग तत्र प्रथमे 12 सूत्रेषु प्रोक्तम् आसीत् वर्गानुक्रमयोगेन यस्यां मात्राष्टकं सुखं वन्दे तामष्टवर्गोत्सा महासिद्ध्यष्टकेश्वरी। ततः एव अत्र वर्गानुक्रमयोगेन देवताष्टकसंयुता अवर्गः प्रथमो देवी वशिनी तत्र संस्थिता। तो ग्रन्थकारस्य मतम् अपि यथा काश्मीरकानां मते नित्या षोडशिका नित्या तन्त्रादौ तन्त्रराजतन्त्रादौ यथा देवतानाम् अष्टकं वशिन्यादि अष्टकं मन्यते तदैव अनेन ग्रन्थकारेण अपि स्वीकृतम्। अवर्ग प्रथमो देवी वशिनी तत्र संस्थिता। अवर्गस्य अधिष्ठात्री अष्टारचक्रे अंतर अष्टारचक्रे वशिनी प्रथमा देवी भवति अवर्गस्य अधिष्ठात्री। तत्परस्तु कवर्गो यस्तत्र कामेश्वरी स्थिता अस्मदादीनां पूजनक्रमम् अनुसृत्य अवर्गस्य दक्षपार्श्वे भवति। यतो यस्माभिः वामावर्तेन वशिन्यादिदेवतानां पूजनं तर्पणादिकं क्रियते अवर्गस्य अग्रे कवर्गे भगवती कामेश्वरी स्थिता। चवर्गस्य अधिष्ठात्री मोदिनी टवर्गस्य विमला एवमेव अन्यत्रापि ऊहनीयम्। अरुणाच्युतवर्गस्य अपवर्गे जैनी स्थिता। सर्वेश्वरी अवर्गे तु शवर्गे कौरणीतः एता वर्गाष्टके सम्यक् अष्टावयव हि देवता अर्चिता पुरुषस्याशु प्रकुर्वन्ति वशं जगत्। तत्र येषाम् आहत्य यद् फलं भवति तज्जगदवश्यम्। किन्तु एकैकम् अपि येषाम् अवान्तरवशिनी कामेश्वरी मोदिनी इत्यादीनाम् एकैकायाः अपि अवान्तरफलं भवति तदर्गे अग्रे वक्ष्यते। वर्गानुक्रमयोगः मातृकायाः अष्टवर्गानुक्रमयोगेन वशिन्यादि कौलिन्यन्ता अष्टवागीश्वरी सहिता पूज्या इत्यर्थः। अवर्ग इत्यादिना देवताष्टकं निर्दिशति वर्गाष्टके अपि इति। वर्गं च यथा योग्यं संश्लेषयति। वर्गं च अष्टवर्गः वर्गाष्टकं स्थितौ सम्यग् अविपर्यस्त्वेन तत्र विपर्यासादिरहितेन सम्यग् नाम अत्र विपर्यासः मानसाङ्कर्यं भवति। यथा पङ्क्तौ भूष्टानं कस्मैचित् परिवेशे तस्मै न दद्यात् अन्याय दद्यात् तेन कश्चित् वैषम्यं जायते। एवमेव विपर्यासः तत्र न कुर्यात्। यथा योगं यथा क्रमं तेषां पूजनं तर्पणम् इत्यादिकं करणीयम्। उद्धरेदित्यादि पंचदशभिर्वशिन्यादि वाग्देवताष्टकं बीजाष्टकं क्रमेण कथयति। वाग्देवतानाम् अवर्गादि विन्यास अवर्गादि परत्वम् उक्त्वा एकैकायाः कूटाक्षरेभ्यः कूटाक्षरं बीजाष्टकं कथयति। कुटिलान्तकं कुटिलः फकारान्तस्य अन्तकं कुटिलः फकारः भवति एकाक्षरकोशे बीजनिघण्टु इत्यस्मिन् कुटिलः भवति फकारः तस्य अन्ते बकारः ब तद्बकार बीजम् अवनिबीजं रकारः अर्थात् बकारः लकारः षष्ठस्वरः ऊकारः। तो किं प्राप्तं ब्लू। ऊर्ध्वं शिरः अर्धहिन्दुकला ऊर्ध्वं शिरः उपरि रेफः
जलतुम्बिकान्यायेन रेफः यथा उपरि गच्छति तथैव उपरि रकारः। षष्ठ उकार ऊर्ध्वशिरः अर्धेन्दुः कला और बिंदुरनुस्वारः। तो अत्र आदौ रेफं वन्य समुद्धृत्य ये अर्थरत्नावलीकार मते अर्थरत्नावलीकार नहीं ये कहा आसीत् द्वितीयः कः भवति ऋजुविमर्शनीकार मते ऋजुविमर्शनीकार मते अवनिः आदौ अस्य कस्यचित् मते रकारः नैव भवति बकार एव भवति बकार लकार ओङ्कारः तो ब्लूम् एव अस्य वशिन्याः बीजाक्षरं ब्लूम् भवति तदतः ततस्तात् कुटिलान्तकं कुटिलः फकारस्यान्तं बकारः तत् बकारबीजम् अग्निबीजं लकारः तत्र अवनिबीजं लकारः अषष्ठ उकारः ऊर्ध्वं शिरः अर्धेन्दुकला तो अर्थात ये ऋजुविमर्शनीकार मते रकारः उपरि रकारः न भवति तो तत्र ब्लूम् एव बीजम् इति उद्ध्रियते उद्धरेत प्रथमं शृणु विद्यांगरूपिणीम् इत्यस्य अयमर्थः आदौ रेफं वह्नि समुद्धृत्य तत्र सर्वादौ रकारः अस्य भेदः स्पष्टं भवति न वा केषाञ्चित् क्रमे रकारः न भवति परेषां क्रमे अस्मदादीनां क्रमे तु रकारः भवति आदौ रेफं वह्नि समुद्धृत्य तत्र कुटिलान्तकम् इति कुटिला फकारः तस्यन्तकं बकारः सर्वादौ रेफः अत्र रेफः रकारः ये उपरि यत् भवति रेफः बकारस्य उपरि रेखा यदि बकारस्य उपरि या रेखा भवति तस्य वर्णस्य पूर्वमेव उच्चारणं भवति बकार अर्थस्य वर्णस्य अधस्तात् यः रेफः तस्य वर्णस्य अनन्तरम् उच्चारणं भवति तो यदि बकारस्य अधः स्यात् तर्हि पुरं यदि उपरि स्यात् रबम् तो बकारम् उद्धरेदिति अवनिबीजस्थं तद् उद्धृताक्षरद्वयं लकारस्थितं कुर्यात् तो रकारः अर्धरकारः उपरि अनन्तरं बकारः अस्य तस्तात् लकारः तदनन्तरं षष्ठस्वरम् ऊकारः समन्वितम् और ऊर्ध्वं वर्धेन्दु बिन्दाख्यम् उद्धृतवर्णचतुष्टयस्य शिरसि अर्धेन्दुं कृत्वा बिन्दुरनुस्वार एतद्वयम् उत्तरेति यथा उपरि रकार बकार लकार ओंकार ऊकार और अनुस्वारः एतद्वशिनी बीजं योगिनां मुखे स्थितं योगिनीनां मुखे स्थितः ये अत्र यद् लिखितं बीजस्य उद्धारः तत् वचोभिः सम्यक् उच्चारयितुं न शक्यते मनसा एव चिन्तनीयम् तर्हि एव प्रोक्तम् एतद्वशिनी बीजं योगिनीनां मुखे स्थितं योगिनीभिः सदा जप्तं योगिन्यः मध्यमायां पश्यन्त्यां वा अस्य बीजाक्षरस्य सदैव जपं कुर्वन्ति तो यदि योगिनीनां अतीव मुखे यद् वर्तते तद् अतीव गुह्यं रहस्यं भवति तो वचोभिः अस्य सम्यक् उच्चारणं न शक्यते अस्य केवलं चिन्तनम् एव भवति यतोहि तत्र अस्मिन् अष्टारे खेचरी मुद्रा भवति एतेषां तत्र वैखरी इत्यस्य व्यापारः न भवति अत एव प्रोक्तं योगिनीनां मुखे स्थितं द्वितीयवर्गप्रथमं तस्य पार्श्ववर्ति त्रिकोणे कवर्गस्य प्रथमाक्षरः ककारः ऐन्द्रारूढम् इति लकारः अधस्तात् नावसं बीजं हकारः आग्नेयस्थं समुत्थरयेत् आग्नेयस्थं आग्नेयो रेफः तत् स्थाने उद्धृतानि वर्णानि यथा भवन्ति तथा कुर्यात् चतुर्थस्वरसंयुक्तं चतुर्थस्वरः ईम्कारः संयुक्तं बिन्दुखण्डेन्दुलङ्कृतं बिन्दु और अनुस्वारयुक्तं चतुर्थस्वरः तद्भवति ककारः लकारः हकारः रकारः ईम्कारः खण्डेन्दु अर्धचं तो अस्य ये कामेश्वर्याः बीजम् एवं भवति पूजावसरे प्रयोगे वा क्लह्रीं कामेश्वर्यै नमः यद्वा क्लह्रीं ऐं ह्रीं श्रीं क्लह्रीं कामेश्वरी श्रीपादुकां पूजयामि तर्पयामि नमः अन्यत्र तु केवलं क्लह्रीं
कामेश्वर्यै ये ललितासहस्रनाम पाठादिकं कुर्वन्ति तेपि वशिन्यादि वाग्देवता वशिन्यादि वाग्देवता। तो तत्र वशिन्यादि वाग्देवतासु एकैकायाः वाग्देवतायाः बीजानाम् अक्षरोद्धारादिकम् अपि सम्यक् अधिगन्तव्यम्। ये परीक्षार्थं पठन्ति तेभ्यस्तु रत्नावली अर्धरत्नावलीकारः और अर्धरत्नावलीकारः शब्द और इति ऋजुविमर्शनीकारयोः मते वशिन्यादीनां बीजमन्त्राणाम् उत्थारे कः भेदः इति मात्रमेव ज्ञातव्यम्। अरुणा पञ्चमस्याधो वारुणं विनियोजयेत् तथो तदधोपीन्द्रबीजं तु सर्वोत्तम अपि परं प्रिये एतत् मोदिनी बीजं सर्वसत्त्वशङ्करम्। पंचमः चंचन जंचन यंग नकारः अरुणात् पंचमः अरुणात् वारुणात् वा पंचमः नकारः वकारः वारुणे विनियोजयेत् वरुणे वकारे विनियोजयेत् इंद्रबीजं नकारः। तो वकार नकार वकार न नकार वकार लकार एतेषां संयोगेन ईपरम् ईकारः। नकार अर्धनकार अर्धवकार अर्धलकार और ईकार कलाबिंदु इति सर्वत्र नादः कलाबिंदु इति सर्वत्र भवति। तो अस्य भवति नकार वकार लकार और ईमकारः। तो भवति मोदिनी बीजं तृतीयं सर्वसत्त्ववशङ्करम्। मोदिनी बीजस्य सर्वसत्त्वानां वश्यार्थं वशीकरणार्थम् अपि अस्य यः स्वतन्त्रोपास्तो मोदिनी वाग्देवतायाः एव तावत् उपासनां कुर्वन्ति तेभ्यः सत्त्वानां वशीकारसिद्धिः प्राप्यते। और ये आहत्य अष्टानां सिद्धिं कुर्वन्ति तेषाम् अंबिका इत्यादि वामा ज्येष्ठा रौद्री अत्र अष्टारे अंबिका वाक् भवति अंबिका देवी भवति। तो तस्याः प्रसादस्थिर्भवति। वायव्यमिन्द्रबीजस्थं षष्ठस्वरसमन्वितं वायव्य यकारः इंद्रः लकारः और षष्ठस्वरः ऊकारः। षष्ठस्वरसमन्वितम् मस्तकाकान्तं बिंदुना परिभूषितम्। यकार लकार यकार लकार अर्धेन्दु वायव्यम इंद्रबीजस्थं या ल यकार लकार अद्य रामसलाही महाभागा न गत। यकार सर्वपाप देहादि संकुचित कर्तृत्वम् उपद्रवो विकल्प बुद्धिः तद् व्येति केन अस्य मोदिनी इति बीजस्य इत्यस्य उपासनया। अच्छा एतत् तन्मोदिनी बीजं सर्वसत्त्ववशं वायव्यमिन्द्र एतत्ते कथितं देवी विमला बीजमुक्तं विमला बीज वायव्यं नुलु मोदिनी बीजं यांद्रं अर्धेन्दुमस्तकांका मस्ता वायव्य भविष्यति नकार यकार मोदिनी और अच्छा अर्थ नकार वकार लकार अग्रे षष्ठः ईकारः नादबिंदु समेतः भवति विमलायाः बीज मोदिनी बीजं लुलिंग मोदिनी बीजं भवति यकार अग्रे लकार ओकार और अनुस्वारः तद्भवति विमला बीजम्। एतत्ते कथितं देवी विमला बीजमुत्तमं सर्वपापक्षयकरं सर्वोपद्रवनाशनम्। मोदिनी बीजेन सर्वसत्त्वस्य वशङ्करः विमला बीजेन सर्वपाप्मा नश्यन्ति
और उपद्रवाणां नाशः भवति। उद्धारः तु सर्वत्र एकसदृशमेव। विवर्षिण्यामपि अर्थरत्नावल्यां जकारः कालमारूढः, कालः मकारः, जकारः कालमारूढः, तदधो ज्वलनाक्षरं ज्वलनाक्षररकारः, चतुर्थस्वरसंभिन्नम् ईकारः और बिंदुनाद समन्वितम् एतत् तदरुणाबीजम् अरुणं सर्वमोहनम्। जकार अग्रे कालम मकार अर्ध जकार मकार जम तदधो ज्वलनाक्षरं जिमृ तस्याग्रे ईं चतुर्थस्वर जिम्री तदनन्तरं बिन्दुनाद जिम्रीं एतत् तदरुणाबीजम् अरुणं सर्वमोहनम्। ये अरुणा वाग्देवतायाः बीजाक्षरं भवति। अनेन सर्वेषां मोहनं भवति। सर्वेऽपि जनाः तं दृष्ट्वा मोहितं किमभूता किमाकारः एतत् किं तस्य तन्मुखालोक मात्रेण मुह्येत् लोकत्रयं मुने लिखितं ललितासहस्रनामसु तस्य मुखस्य अवलोकनेनैव सर्वेऽपि लोकाः व्यामुह्यन्ते। तो तद्वत् तत् भवति यतो हि भगवती वशिन्यादिवाग्देवतानाम् अधिष्ठात्री। किवबीजं हकारः सदादिस्तं मधस्ताद् ऐन्द्रवारुणौ। हकारस्य आदिः सकारः, ऐन्द्रं लकारः, वारुणः ऊकारः। अच्छा, ऊकारः उद्धरेत मोदिनी वर्ग चतुर्थम परमेश्वरी। तो मेदिनी बीजम एवं वर्ग चतुर्थम परमेश्वरी अधः कालाग्निवायव्यान क्रमेण विनियोजय। अतः जागा कामेश्वरी वज्रेश्वरी भगव मोदिनी युनुं विला तंत्र जिम्रें गणेश्वर अरुणा अरुणायाः तत्र सर्वसम्मोहनं फलम् अरुणा जयिनी तदनन्तरं जयिनी जयिन्याः भवति शिवबीज तदनन्तरं हकारस्यादि सकारः ह स ल ऐन्द्रः वरुणः वकारः ऊकारः हसलव्युं हसलव्युं हसलव्युं। एवं जकारं कालमारूढ़ं कालो मकारः तं जकारस्य तः कुर्यात् ज्वलनाक्षरं मकारस्य अधोदेशे रेफा सम्पादयेत् चतुर्दश चतुर्धस्वरमिति चतुर्धस्वर ईकारः तेन संयुक्तं यथा भवति शिरस्थानं तथा कर्तव्यम् इत्यर्थः। एतत् चतुष्पिण्डात्मकम् आरुणं बीजम् आरुणं बीजम् अरुणायाः बीजम् जकार मकार रकार ईंकारोपेतम् उपरि अस्माभिः अधिगतं जिम्रीं बीजं संपूर्णं जगतीं मोहयति। शिवबीजम् इत्यादि शिवबीजं हकारस्तदादिस्थं सकारः हकारः सकारः तदनन्तरं सकारस्य अधोदेशे लकारः वारुणं च वकारः ह स ल व। तो यदि अत्र अधोदेश इति अर्धहलन्तं कृत्वा तस्य अग्रे एतेषां बीजाक्षराणां संयोगः क्रियते। वायव्यं यकारः उपरोधभिन्नं मुकारात् उपरि स्थितम् ऊकारात् सम्बद्धं कुर्यात्। उद्धृतषडक्षराणां हकारः एकः सकारः द्वितीयः लकारः तृतीयः वकारः चतुर्थः यकारः पञ्चमः ऊकारः षष्ठः। एवं आहत्य षट्पिण्डात्मकं सर्वरोगभयापहं सर्वेषां आयुर्भयङ्करम् इति भवति एतेषां स्वतन्त्रोपास्तो एतेषां फलम्। अच्छा, अर्धरत्नावलीकारमते शिवबीज हकार सकारः हकारस्य दः सकारः अधः इति अग्रे। यतो हि केषाञ्चित् बीजाक्षरेषु हकार इस्य अग्रे सकार लिख्यते तस्यापि अग्रे लकारः तस्यापि अधस्ताद् वकारः तस्यापि अधस्ताद् यकारः। तो एवं एकस्मिन्नेव षड्पिण्डात्मकम् एकस्मिन्नेव कूटाक्षरे लिख्यन्ते। तो अन्यत् सामान्यमेव वयोः उद्धरेन मोदिनी वर्ग चतुर्थम परमेश्वरी अधः कालाग्निवायव्यान् क्रमेण विनियोजये।
अमरेश्वरी बीजत्वाद आयुर्बीजम ओकारः और ईश्वरः कला, तो तत्र झकार मकार ऊकार यकार और अधस्तात् रेफः दत्वा सर्वेश्वरी बीजम सर्वेश्वरी बीजम उद्ध्रियते। तो अस्य फलं सर्वत्रैव अपराजितं, सर्वत्र अस्य स तु केनापि कुत्रापि अस्य बीजाक्षरस्य उपासकस्य क्वापि पराजयः न भवति। मोदिनी वर्गश्च वर्गः चतुर्थो झकारः, झकारं प्रथममुत्तरे झकारम् अधः कालाग्निवायव्यान् क्रमेण विनियोजयेत्। कालः मकारः, अग्निः रेफः, वायव्यः यकारः। झ मा र य तेन क्रमेण झकारस्य अधोदेशे योजयेत्, अर्थात् तत् आहत्य किं भवति झमर्युं। तो एतेन सर्वाणि सत्त्वानि साधकस्य वशे करोति इति अस्य रत्नावलीकारस्य ऋजुमर्ष्णिकात्न अर्थरत्नावलीकारस्य मतम्। अन्यत्र तु सर्वत्र विजयी भवति इत्येवस्य फलं प्रोक्तम्। कौलिनीमन्त्रस्य कौलिनी पञ्चमं देवी कालबीजोपरि स्थितम्। अत्र कौलिनी पञ्चमं कालबीजोपरि स्थितं सर्वाधस्तापि तथा वह्निबीजं नियोजयेत्। तो अत्र बीजानि सुभगोदये एवं लिखितं। कौलिनीवर्गः शवर्गः तत्र यथा कौलिनी वशिनी कामेश्वरी मोदिनी विमले अरुणा जैनी सर्वेश्वरी कौलिनी वर्गः शवर्गः भवति। यरलवानां श इत्यस्य निष्ठात्री कौलिनी वर्गः। कौलिनी वर्गस्य पञ्चमः अक्षरः भवति क्षकारः। शवर्गस्तस्य पञ्चमं क्षकारः कालबीजोपरि स्थितं क्षकारः। और कालबीजम कौलिनी पंचमम क्षकारः वह्निबीज रेफः, अर्थात् एतानि क्षकारः मकारः रकारः ईंकारः एतानाहत्य भवति कौलिनी वाग्देवतायाः बीजाक्षरम्। कौलिनी बीजाक्षरम् कौलिनी पंचमं देवी कालबीजोपरि स्थितं सर्वाधः कौलिनी पंचमं क्षकारः कालबीजः कालबीजोपरि स्थितं मकारः कालबीजं मकारः आहत्य क्षकार मकार रकार क्षमरीम् इति अस्य उद्धारः भवति। एतद्बीजवरं पत्रे कौलिनी रूपमास्थितं कौलिनी रूपमास्थितम्। एवमेतानि बीजानि क्रमादष्टौ महेश्वरी कथितानि मयि इदानीं ऋणुविद्यांगरूपिणी। कौलिनी वशिन्यादि तत्र अस्मिन् क्रमे यतोहि अनुष्ठानक्रमः प्रयोगविधि गुरुक्रमादेव अधिगन्तव्यं। तत्र आदौ करशुद्धिः भवति त्रैलोक्यमोहनचक्रस्य मां स इत्यनेन, अङ्गादिन्यासः इङ्क्लीं सवाला इत्यनेन भवति। तदनन्तरं तत्र षडङ्गन्यासः भवति, अङ्गन्यासः श्रीचक्रायणं साध्यसिद्धासनं वशिन्यादिवा तदनन्तरं सर्वसिद्धायनं साध्यसिद्धासनाय नमः। तदनन्तरं भवति वशिन्यादिवाग्दितानां न्यासः। अत्र विपरीतक्रमेण यद्वा व्यत्यासेन क्रियते, यतोहि जनाः स्वयं पुस्तकम् आदाय अनुष्ठानादौ प्रवृत्ताः न भवेयुः इति कृत्वा तत्र द्विक्रमेण सर्वं गोपितं भगवतः परमेश्वरे। कालबीजं मकारः तदुपरि तत्शिरसि स्थितं यथा भवति तत् स्पष्टम् अधीतम् एव अस्माभिः। शिवानन्दविरचितः शुभगोदयो अत्रैव परिशिष्टे प्रकाश्यते। अस्मिन् परिशिष्टे शिवानन्दविरचितः सुभगोदय टीका वर्तते। एकस्य सुभगोदय पंचकं तत्र येषां भवति सनकसनन्दन इत्यादीनां तत्र इमानि बीजानि द्रष्टव्यानि। एवमेव अग्रेपि सुभगोदय नाम्ना निर्दिष्टा विषयाः तत्रैव अन्वेषणीया। अर्धरत्नावल्याम् अपि इमानि बीजानि उद्धृतानि अत्रैव अवलोकनीयानि।
वामिकेश्वरी मदविवरणे सेतुबन्धे च तथैव। तो एवं मातृकानाम् एवमेतानि बीजानि क्रमादष्टौ महेश्वरी वशिनी कामेश्वरी मोदिनी विमला अरुणा जयिनी सर्वेश्वरी कौलिनी एतेषां कौलिनी इत्यादि अष्टवर्गस्य देवतानां यत् प्रथमे वन्देताम् अष्टवर्गोत्तमः आसीत् यश्वकेश्वरीम् इति यदुक्तमासीत् तत्र अष्टवर्गाणां देवतानां बीजाक्षराणि कूटाक्षराणि उद्धृत्य तेषाम् अत्र येषां दिक् दीयते सङ्केतः वर्तते उदाहृतानि सन्ति कथितानि मयेदानि शृणु विद्याङ्गरूपिणी। तदनन्तरं विद्यायाः अङ्गभूतायाः काचन करशुत्यादिविद्याः सन्ति तानि उच्यन्ते ता विद्याः उच्यन्ते। यतोहि यदा अङ्गे वैकल्यं न भूत् इति कृत्वा अङ्गहीनं मनुर्जप्त्वा भस्मन्याहुति समं भवेत्। यदा भस्मनि आहुतिर्दीयते तथैव अङ्गहीनो मनुः न जप्यते। तो तत्र यन्त्रं तस्य विद्या यन्त्रं श्रीचक्रं तस्य अनुष्ठानप्रकाराः एतेषां सर्वेषामेव ज्ञानम् अनिवार्यम्। आत्मासनगतां चापि तथा च करशुद्धिविद्या तथाङ्गन्यास आत्मासनं चक्रासनं सर्वसिद्धिसाध्यसिद्धासनम् एवम् आसनचतुष्कम् आत्मासनम् इत्यादिकं सम्पूर्णम् अग्रे वक्ष्यामि इति लिख्यते। सर्वमन्त्रासनगतां साध्यसिद्धासनस्थितां देव्यावाहनविद्यां च मूलविद्यां श्रुत्ये वाग्भवं प्रथमं देवी कामराजद्वितीयकम् अच प्रिये इति आमन्त्रणयोग्यता प्रदर्शनम्। कस्मै दीयते विद्या कस्मै दीयते इति अत्र सांख्या कस्मैश्चित् ब्राह्मणग्रन्थः उदाह्रियते। ब्रह्मचारी धनदायी मेधावी श्रोत्रियप्रियः विद्या वा विद्यां यः प्राह तानि तीर्थानि शृण्वम। तो एकः ब्रह्मचारी यः शुश्रूषया गुरोः सकाशात् विद्याम् अध्येति। धनदायी यः पुष्कलं धनं दत्त्वा विद्याम् आसाद्यते येन। यः मेधावी नाम यतीव मेधा यस्य बहु मन्त्रयन्त्रादीनां धारणे यस्य योग्यता भवति तस्मै देयं। श्रोत्रियाय ब्रह्मनिष्ठाय वेदादि पारंगताय दीयते। प्रियाय वा दीयते। यः विद्यया विद्यां प्रयच्छति तस्मै वा दीयते। विद्यास्थानानि सन्ति। अत एव किं प्रोक्तं शृणु प्रिये। प्रियाय अपि विद्या यः अतीव प्रियः नाम दर्शने प्रिय नहीं ये यं दृष्ट्वा महात्मानः प्रीणन्ति तादृशाय दीयते। वाग्भवं प्रथमं देवी कामराजं द्वितीयकं शान्तान्तं कादिसंयुक्तम् ऐकारान्तान्तयोजितम् एषा विद्या महात्महेशानि तरशुद्धि करी स्मृता। तो कादिसंयुक्तम् ऐकारान्तयोजितम् एषा विद्या महेशानि करशुद्धि करीमता। तो करशुद्धि मुद्रा प्रथमम् अहं विमर्श प्रथम कला अनुत्तराक्षम्। वाग्भवं वाचां प्रसवस्थानं यत्र कश्चित् अस्मिन् बहुभेदः वर्तते तथैव ये केवलम् अध्ययनाय एव भवति। अस्य ऋजुमर्शनिकारेण कारमते तु वाग्भवं सार्धैकेन सूत्रेण करशुद्धिविद्याम् आह। प्रथमम् अहं विवर्ष प्रथमकला अनुत्तराक्षरम् अकारः। वाग्भवम् इति वाचा प्रथमस्थानम् अनुत्तर तो वाचां प्रथमस्थानम् अपि प्रथमम् एव अनुत्तरम् एव विशिंशति। अकारः सर्ववर्णाद्यः प्रकाशः परमशिव अकारोऽन्त्यः कलारूपो विमर्शाख्य प्रतीयत अनयो सामरस्यं यत् परस्मिन् महसि स्फुटम् अवर्णः सर्ववर्णानां व्यापकस्त्रिविधः स्मृतः। तो सिद्धामतेति कुंडलिनी बीज अकारो वै सर्वा वा कत्तिर्यारण्यके इति आ इति ब्रह्मा तत्रागतमहम् इति छन्दः पुरुष इति यमचो वा यमवोजामक्षसाम्नाय एव तस्य एतस्य अकारो रसः
यमवोचाम् अक्षरसमाम्नाय एव तस्य एतस्य अकारो रसः सर्वेषामेव अक्षराणाम् अकारः रसः भवति इति एवमनुत्तरप्रसंगात् विश्वस्य विश्वत्र प्रकाशितम् इत्थम् अनुत्तरस्य वाग्भवत्वम् अविधाय आनन्दस्य कामराजसंज्ञत्वम् आह प्रथमकूटरस्य अम्मां सौ इति मन्त्रस्य अकार एव वाग्भवः द्वितीयस्य आकारस्य कामराजात्मकत्वम् अत्र साधितम् और सकार सविसर्गः सौकार इति तु सामान्यम् द्वितीयकम् आनन्दः शिवतद्बीजं कामराजसंज्ञकं प्रसरन्ती आनन्दरूपा इत्यत्र महासमृद्धिरूपा आनन्दात्मना व्याख्यातत्वात् अनुत्तरानन्दौ सबिन्दुतौ इति सम्प्रदाय अर्थात् आम् अकारः प्रथमः वाग्भवः आकारः द्वितीयः और तृतीयः भवति शान्तः तत्र शान्तान्तं षकारस्य अन्तं स तृतीयः ऊष्माणां तृतीयः बीज वर्णः भवति सकारः दन्ती सकारः कादि संयुतः ककारः आदिः यस्य ककारस्य आदिः विसर्गः अकारादिक्रमेण अवामिमो अह अह भवति और तस्य अनन्तरं भवति ककारः ककारस्य प्रथमः भवति षोडशस्वरः विसर्गः अर्थात् विसर्गः ऐकारान्तः ऐकारस्य अन्ते औकारः औकारः तद्भवति औ एष इति अस्यार्थः एवं प्रकार वाग्भव कामराज शक्त्यात्मिका विद्या करशुद्धिकरी अस्य स्थानानि अपि रुद्रयामलतन्त्रे निर्दिष्टम् ऐ औ मध्यगतं बीजं वाग्विधानाय केवलं रुद्रयामलतन्त्रे तु निर्दिष्टं परमाक्षरम् मादनं शक्रसंयुक्तं तत्र भवति करशुद्धिकरी विद्या तत्र अम् आम् औम् आम् सौ आम् सौ पार्श्वयोः करतलगर्भिष्ठयोः पार्श्वयोः अस्य विनियोगः क्रियते अस्य नाम करशुद्धिकरी विद्या मादनं शक्रसंयुक्तं चतुर्थस्वरभूषितं संयुतम् ऊर्ध्वमर्धेन्दुबिन्द्वाढ्यम् आद्यन्ते परं पुनः शान्तान्तं कार्यसंयुक्तम् ऐकारान्तान्तयोजितम् एषा विद्या महाविद्या योगिनीनां महोदयः ये अस्य कामबीजः अस्य द्वितीयः भवति सर्वरक्षाकरी विद्या तस्य सर्वरक्षाकरी विद्यायाः अद्य ये करशुद्धिविद्यायाः उद्धारः सर्वेभ्यः अधिगन्तव्यं श्वः अस्य विचारः भविष्यति किं नाम अत्र सर्वादौ सर्वकरशुद्धिकरी विद्या भवति तदनन्तरं सर्वरक्षाकरी विद्या भवति तदनन्तरं भवति दिव्यात्म आसवानासनाय नमः श्रीचक्रासन सर्वमन्त्रासन साध्यसिद्धासन एतेषां सर्वसिद्धासनाय नमः एकैकं कृत्वा अस्य पाठविचारः श्वः करिष्यामः किञ्चित् प्रपञ्चसारावलोक्यते भोविजी जी प्रणम्यन्ते स्वामीजी Alright. पञ्चसारा अस्माभिः किं कुत्र पर्यन्तम् अधीतं पुरुषात् पुरुषविद्या आसीत् अद्य प्रपञ्चसारे पुरुषविद्यायाः उद्धारः भवति स्म त्रयोविंशपट धर्मवित्तसुखमोक्षफलाप्तो योषितामहुजनां परवरं यत् मन्त्ररत्नमतिगुह्यमिदानीं वक्षति मतिमतामपि रम्यम् पुरुषविद्या पुरुषरत्नविद्या धर्म अर्थ काम इत्यादीनां सम्पादयित्री वर्तते
योषितामपि नृणां प्रवरं यत् योषितामपि नृणां योषिताम् अपि नृणाम् अर्थात पुरुषोत्तमः पुरुषोत्तमस्य प्रवराणां मंत्ररत्नम् अतिगुह्यम् इदानीं मतिमताम् अपि रम्यं ये बुद्धिमांसः सन्ति येषां कृते यः अतीव रोचते तादृशीं विद्याम् इदानीं इदानीं वक्ष्यते वस्य फलं किं दौर्भाग्यव्याधिदारिद्र्य पठ्यताम् ये अग्रे सरलं ये दौर्भाग्य व्याधि दारिद्र्य जरा शोक भयात्वा भर्तृ राज्य विभूताक्त त्रौ विघ्नार्ताक्त दीप्त्वा स्त्री विघ्न आर्ताः तदीप्सवः स्त्री विघ्नेन ये आर्ताः सन्ति तदीप्सवः पुत्र सत्यार्थिनो युद्ध जय कामान्य वंचिता भूतार्थ क्लिष्ट संसार वस्य संबन नार्पिना बलि सिद्ध्यर्थ निश्चैव अंतर्धाना अभिकांक्षिणः शत्रुभिः परिभूताश्च सर्वविघ्नैः उपद्रतः मारणोत्काटन द्वेष स्तंभ कर्षण कांक्षिणः भजेयु सर्व थैवैनं मंत्रं त्रैलोक्यमोहनं हृदय पुरुषोत्तमान्ते त्वत्प्रतिरूपेति चापि संभाष्य लक्ष्मी निवास परतो जगदादौ सफल इत्युदाहृत्य तस्य अर्थः हृदय इति नमः नमस्कारः नमः पुरुषोत्तम अप्रतिरूप लक्ष्मी निवास जगत सकल जगत शोभन जगत श्री हृदय विदारण त्रिभुवन समनुन्मादकारी सुरासुर मनुज सुंदरी जनमनांसी तापय वीप्स्य तापय अर्थं मूलम् अस्य उदाहरितं मूलं भविष्यति अत्र द्वादशान्त ओम नमो ह्रीं परशा पराय पुरुषात्मने ना ये दो आज्ञा मंत्रम स्युः अवशिष्टं मंत्रांशं संपूर्णं मंत्र अग्रे वक्ष्यते भवता केवलं पठ्यते एव ओम नमः पुरुषोत्तमाय अमुष्य सुरासुर सुंदरी जनमनांसि तापय हुंफट तुरु किं तिष्ठसि यावत् तावत् समीहितं मे सिद्धं भवति हुंफट नमः इति तापनमन्त्र अत्र एकैकस्य मारण तापन इत्यादि मूर्छन आकर्षण द्रावण इत्यादीनाम् एकैकस्य अस्मिन् विनियोगः वर्तते तो भवता केवलं पठ्यते एव अस्य केवलं ज्ञानं भवति प्रपञ्चसारे यत् लिखितं तत् ज्ञातव्यम् और यदि परीक्षायां यत् पृच्छति तस्य प्रत्युत्तरं प्रदेयम् अनुष्ठानं तु नैव करेत् पठ्यते अग्रे पठ्यताम् निद्रां बालीनमाभाष्य ब्रूयादपि ततः परं मोहिद्रावयेति च भूयः काकर्षयेत् उदीर्यान्तः समस्तपरं सुभगं सर्वपदयोस्तु मध्यतः प्रवदेत् सौभाग्यसृष्टिवह्निं सर्वाधिकं कामशब्दं च तन्द्री श्रीकण्ठाद्यं सत्सवनं कं हनद्वयं च विदेत् चक्रेण वातगदयः खड्गेन च करुबाणैश्च बिन्दद्वयं च पाशेनांशे घटद्वयि समाभाष्य भूयों कुटेन ताड्य तुरुयुग्मकञ्च किञ्च प्रवदेत् तिष्ठति तावद् यावत् समीहितं मे समाभाष्य सिद्धिं भवतु च हुंफट् नमोऽन्त्रिकं मन्त्रम् उद्धरेन् मन्त्री मन्मथबीजोपेतं ताराद्यन्तरसिद्धिदं भवति मंत्रपदानि द्वादश विद्या आज्ञापदानि कावन्ति सम्बुध्यन्ता हुंफट्पदान्विताः क्षेमे मन्त्राख्यो मध्यनरान्ते च परे गदिता मुनिर्भिर्मनोर्मुष्यः पुनः पठ्यताम् ऋषिस्तु जयमनि प्रोक्त छन्दस्तु जगतीष्यते सर्वलोकशरण्योऽवतो देवता पुरुषोत्तम त्रिभुवन मनोन्मादकरेति च हृदयं सकलान्ते जगत्सोवण इत्यपि फलक्ष्मीदयितेत्येवं शिरो मंत्र उदाहरता मन्मथोत्तम शब्दान्ते अंगजे कामदीपिनी शिखा सुभग शब्दं तु परमाद्यन्तदन्ततः सर्वसौभाग्य इत्यन्ते करम
प्रतिरूपकं केशवस्मरणवर्णान्ते जातिं च कवचं विदुः हृदयोर्मध्ये मनुजसुन्दरी विदारणपदं तस्मात् सर्वप्रहरणेति च धर सर्वपदान्ते तु कामिकं युग्मकं हृदयान्ते बन्धना नित्यथा आकर्षयन् दीप्त्यै ततो महाबलेत्येदस्त्र मन्त्रमुदीरितं त्रिभुवनेश्वर सर्वान्ते जनेत्युक्त्वा मनसिता हनदारयोर्युग्मं पृथङ् मे वशमानय नेत्रं तारादिका सर्वे हुंसडन्ता नमोऽन्तिका त्रैलोक्यमोहनान्ते तु हृषिकेशा प्रतीति च रूपमन्मथ सर्वस्त्री हृदयाकर्षणेति च अगच्छागच्छ च नमो मन्त्रा स्याद्व्यापकाव्य आवाहादि विसर्गान्ते सूक्तोऽयं चापि सूरिभिः सुदर्शन महाचक्र राजेत्युक्त्वा धमद्वयं सर्वदुष्टभयान्ते तु कुरुच्छिन्दयुगन्तकः विदाग यद्वयान्ते तु परमन्त्रान् ग्रस ग्रस भक्ष्यद्वय भूतानि त्रासयद्वयवर्खट् चक्राय नम इत्येषा चक्रमन्त्रः प्रकीर्तिता शङ्खमन्त्रो जलचराय स्वाहेति परिकीर्तिता कौमोदकी महान्ते तु बले सर्वासुरान्तिका प्रसीद हों फट् स्वाहेति गदा मंत्र उदाहता संवर्तकान्ते गदा पदम इत्यादीनां मंत्रा किन्ति अत्र पुरुषविद्यायाः अन्तर्गताः ये मंत्राः सन्ति ते एवं विधा भवति। अत्र नारायणवर्म केनचित् स्मर्यते? नारायणवर्म गदे शनि स्पर्शन विस्फुलिंगे निष्पिंड जित प्रियास्य कुष्माण्डवै नायक सिद्धरशो भूतग्रहाश्चूर्णयारि चुरण्यारि तद्वत् चक्रमन्त्रम् अविवर्तते। भीमस्वनोरेर्हृदयानि धारय शङ्खमन्त्रः किम्? तुम विधानास्य वरास वरारि सैन्यम युक्तो वचन बदली। तो एवं शंख चक्र गदा पद्म इत्यादीनां तत्र केवल तत्र प्रार्थना मात्रं वर्तते। अत्र एकैकस्य मन्त्रस्य उद्धारः तस्य पृथगनुष्ठानम् अपि वर्तते। शङ्खमन्त्रः जलचराय स्वाहा शङ्खमन्त्रः सुदर्शन महाचक्र राज इत्युक्त्वा धमद्वयं दुष्ट सर्वदुष्ट भयान्ते तु कुरुछिन्दयुगं तथा सर्वदुष्ट भयं छिन्दि छिन्दि विदारय विदारय परमन्त्रान् ग्रस ग्रस भक्षय भक्षय त्रासय त्रासय द्विवारं प्रोक्ता वर्म नाम ओम फट् नमः चक्राय नमः इति चक्रमन्त्रम्। शङ्खमन्त्रो जलचराय स्वाहेति परिकीर्तितः जलचराय स्वाहा इति शङ्खमन्त्रः। कौमोदकी महान्ते तु बले सर्वासुरान्तकी प्रसीद हुं फट् स्वाहेति गदामन्त्र उदाहरितः। तस्य गदामन्त्रस्य रीत्या किं भविष्यति? कौमोदकी बले सर्वसुरान्तकी प्रसीद हुं फट् स्वाहा। संवर्तकानि मुसलमन्त्रं संवर्तकान्ते मुसलपोथय पोथय हुं फट् स्वाहा इति मौसलगः मन्त्रः। शार्ङ्गमन्त्रः शार्ङ्गाय सशराय शार्ङ्गस्य खड्गतीक्ष्णान्ते छिन्दि इति खड्गमन्त्रः। अंकुशाद्यं घट्टयुगम् अंकुशः आं घट्टयुगम् आं ह्रीं क्रों घट्टयुगम् अंकुशस्य समीरितम् अंकुशमन्त्रम्। सानन्तलोहितं पत्र ಈಗ ಅವಲೋಕ್ಯಾಮः अंकुशमन्त्रः किम्? घट्टयुगम् अस्मिन् विवरणेऽपि न लिखितम्। एवम् अंकुशे मन्त्रं वह्निजाया सानन्तलोहितवकौ बन्धाकर्षय वीप्सगौ वह्निजाया जपाशस्य समुद्राभिर्न्यसीदिम। वह्निजाया स्वाहा पाशः आम और स्वाहान्तः पक्षिराजाय तस्य मंत्र प्रकीर्तितः। पक्षिराजाय पक्षिराज मंत्रं पक्षिराजाय
त्रैलोक्यमोहनाय विद्महे स्मराय धीमहि तन्नो विष्णुः प्रचोदयात् इति त्रैलोक्यमोहनमुक्तम्। गायत्र्येषा तयार्जासु स्थानद्रव्याणि अनया गायत्र्या, अर्थात त्रैलोक्यमोहनाय विद्महे और स्मराय धीमहि तन्नो विष्णुः प्रचोदयात् अनेन मंत्रेण पूजाद्रव्याणां शोधनं कुर्यात्। यस्तै द्वादशभिर्मन्त्रे नमोन्तैः अर्च्यते हरिः। द्वादशमन्त्रे एतावता ये प्रोक्ता एभ्यः एकैकेन स्वतन्त्रोपास्तो और समस्तैः अर्चत नमोन्तैः हरिः अर्च्यते। भृगुस्सविन्दुस्खड्गेशो देव्या मन्त्र उदाहृतम्। देव्याः महालक्ष्म्याः मन्त्रः भृगुः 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 अस्मिन् इन्द्रियां यशाव तावद्भवता पठ्यते। जी जी वेरी गुड। सूक्ष्मा मर्महसेन क्लीबहीनैः खरैरफौ लक्ष्म्याग्रादीनान्तु शक्तीनां मन्त्रा पूजा विधौ स्मृता उद्यदिनेन्दुपयोदभ्रमरपीकारावकुसुमसौरभ्ये सुमनोहरे च कल्पकवृक्षाद्याने रमापतिं ध्यायेत् अरुणारविन्दकर्णिका मध्ये गरुडोपरिस्थितं देवम् उद्यदिनकरकोटिप्रतिमं सिन्दूरनवजवाकान्तिं दरचापमुसलपाशान् चक्रासिगदाङ्कुशान् भुजैर्ददानम् अतिह्रयौवन मुखसौन्दर्यातिशय साम्य निर्मुक्तम् अतिविह्वलं स्मरे और परैः प्रतिरुचिरा औदार्य कांति सौरभाल लावण्य सुधारसे जगत् सकलं किंचन मृः श्रीमन्त्रः त्रागतः। भृगुः सकारः, खड्गीशः वकारः और स्वं भवति श्रीमन्त्रः। तत्र लक्ष्म्यादि अष्टदेवतानां पूजनं प्रत्येकस्य अग्रे स्वं बीजम् आरोप्य स्वं सूक्ष्मा अमरा महासेन षण्ढ रीरेति स्वरान् नियोज्य एतान् विहाय द्वादशाक्षराणां द्वादशस्वरान् विनियुज्य भवति श्रीबीजं लक्ष्म्याः बीजम्। इदानीं त्रैलोक्यमोहनस्य साधनायां लक्ष्मी सरस्वती रतिप्रीतिः कीर्तिकान्तिः तुष्टिपुष्टिः इति अष्टशक्तीनां पूजनं भवति। अत्र ध्यानं किम् उत्यद्दिनेन्दुपयोदभ्रमर पिकारावकुसुमसौरभ्ये सुमनोहरे च कल्पकवृक्षोद्याने रमापतिं ध्यायेत। अरुणारविन्दकर्णिका मध्ये गरुडोपरि स्थितं देवम् उत्यद्दिनकरकोटिप्रतिमं सिन्दूरनवजवाकान्ति। अत्र रक्तवर्णं ध्यायति रमापतिं भगवतः भगवान् विष्णोः सिन्दूरनवजवाकान्तिं भगवन्तं ध्यायेत। दरचापमुशलपाशान् चक्रासि गदाङ्कुशान् भुजैर्दधानम् अतिहृद्य यौवनोन्मुखसौन्दर्यातिशय साम्यनिर्मुक्तम्। साम्यनिर्मुक्तम् अर्थात् यस्य अतुलः ये रूप औदार्य कांति सौरभ लावण्य माधुर्य सौंदर्य इत्यादि नाम यह यस्य कश्चित् प्रतिमा एव न भवति। अतिबलं समरस्य शरैः रतिविकिराम् औदार्य कांति सौरभ लावण्य सुधाबीजैर्जगत् सकालम् 40तमः श्लोकः अत्र व्याकुलितं खण्डितं। अत्राभिनाश अतिबलस्मरस्य शक्तैः अतिरुचिरा औदार्यकान्ति सौम्राकाजी जातम् सिञ्चन्नमिव समस्तानुग्रहिणं श्रीमुखाब्ज सक्त सुदर्शम् वामौरुजङ्घकतया लिङ्गितदेहं श्रिया मदोत्कटया श्रिया आलिङ्गितदेहं भगवन्तं श्री पुरुषोत्तमं ध्यायेत्। अग्रे पठ्यतां तदवक्ताम्बुरुहासव पिपासित भ्रान्त नेत्र षट्पदया तस्याः वामाङ्गे वामोरु स्थितायाः श्रियः वक्त्राम्बुरुह आसव पिपासित भ्रान्त नेत्र षट्पदः नेत्रभृङ्गेन
रोमांच हर्ष निर्गत जल मुक्ता अलंकृतांगया सततम वामकर स्थाम्बुजया प्राप्त कनकाभया अतिसुंदरिया अनुभव सौंदर्येण च सर्वाभरणैरुपीतया अतिमुदा विश्वग बहुप्रकारैरनेकैः सपरिच्छदैश्चदेवगणैः गन्धर्वदैत्यैः रक्षो यक्षपन्नगैर्मुनीन्द्रैश्च संसेवितम् पुरंद्री वृंदैश्चानंगबाण संतप्तैः भाव आव मधुर स्मृति वक्तृ प्रक्षेपण सबलित भाषण जातैः स्पष्ट कक्ष जगनस्तन भारी सृस्त वस्त्र चिगुरैर्मदलूलैः एवं विधा सर्वेभ्यः गंधर्व दैत्य यक्ष राक्षस पन्नग मुनि इत्यादीनां पुरीन्द्रवृन्दैः योषितादिभ्यः यः सेव्यमानः स्थितः ताकीदृशः क्षरितमदवारि स्वेदकस्रैर्विवस्त्रैर्मदन विगतगज्जैः स्पन्दमानाधरोष्ठैः मृदुदर्गर्पदमा कृप्तनत्यञ्जलिकैः शिरसिमुषितधैर्यैः कम्पिताशेषवेदं मदविह्वलाभिः भगवतः रिरंसया ये अतीव विफलाः सन्ति कामार्ता ताभिः गन्धर्वयक्ष नागपन्नग किन्नर येषां योषितादिभिः संसेव्यमानं भगवन्तं पुरुषोत्तमं ध्याये जुरार्तिषु सद्भिः शरीरेषु शरीरदारिद्र्यमन्मथस्यातिघोरैः समाप्यायितैः तस्य लावण्यदृष्ट्या समुत्थाय विष्णोस्तवेवाक्यात् ज्वरार्धाः ये श्वसन्ति शरीरैः पतन्ति ये मनमथेन अधिघोरेण मनमथस्य शरैः धारिताः सा समाप्यायितैः तस्य लावण्य भगवतः लावण्यदृष्ट्या ते समाप्यायिता पुनः उत्थाय विष्णोः तमेवाप्यात् ते विष्णुं प्रति आगच्छन्ति भिः योषितादिभिः परिवृतां भगवन्तं ध्यायेत अग्रे पठ्यतां करतलकल्पितकोकुनदैस्तत् पतियुगलं सदयुगलं पुनः परिपूज्य नयनजलैस्तगद्वाक्यैर्भव परमेश्वरपति शरणं न इत्थं संसार्थितं तं सकलसुरवस्त्री सहस्रैरजत्तं दिव्यै भोगार्थिपिश्चाप्य तिलमुनिवरैर्भक्तितो मुक्तिकामैः ध्यात्वा लक्षार्धसंख्यं जपतु मनमिमं प्राप्तमन्त्राभिषिक्ता द्रव्यैरेतैस्तिरुवन् भवति मनो वरस्यादिक्रियासु एवं ध्यायानः लक्षार्धसंख्या 50,000 मनु उपर्युक्तं मनु पुरुषोत्तमवनं जपन् तस्य जपं विधाय कथं प्राप्तमन्त्रादीक्षोऽभिषिक्ताः गुणाभिः विधिवदधिकारादीन् अधिकारं परीक्षमन्त्रदीक्षा क्रिय एवं मन्त्रम् अधिगस्य गुरोः सकाशात् अधीत्य मन्त्रम् अधिगत्य अनन्तरं तस्य प्रथमाभिषेकानन्तरं 50,000 मन्त्राणां मन्त्रस्य जपं कुर्यात् एभ्यः द्रव्ये अर्थात् अधोलिखितेभ्यः द्रव्येभ्यः भवति मनोवर साधिकारी क्रियासु उपरि यत् काम्य तद् मारणं शोषणं द्रावणं रोषणम् अर्षणम् इत्यादि यत् काम्यप्रयोगाः आसन् तेषु प्रयोगेषु अधिकारः भवति कृतपुरश्चरणस्यैव नित्यकर्मसु निरतस्य काम्ये नैमित्तिके अधिकारः नैमित्तिकेऽपि नैमित्तिके निरतस्य काम्ये अधिकारः पुरश्चरणं विना एव यः काम्ये प्रवृत्तः तस्य महती विनष्टिर्भवति द्रव्याणि शतं दधि घृतं पयः पृथकया युतं जाज्यः विषा शतं दधि इत्यनेन किम् शतं दधिः दधिघृतं एकशत आहुतय आहुति इत्यस्य इत्यनेन अन्वयः एकशत तत्र एकैकेन शतं कृत्वा दधना एकशतं घृतेन एकशतं पयसा एकशतं पृथगथा अयुतं साज्यः विषा यद्वा आहत्य अयुतं 10,000 साज्यः विषा घृतं श्रितेन पयसा उन्नेत द्रविमिदं
तथा साक्षततिले अक्षततिलैः दशशत दशश दश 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 दशशतोन्मितं त्रिमधुरभिर्वरैश्चार्तवफले ऋतुफलेन त्रिमधुभिः अभ्यक्तैः ऋतुफलैः आर्तवफलैः आहुति अनेन मन्त्रेण हुनेत आहुतिं दत्यात् पलाशसमिधां ततः एकशतपलाशसमिधा समिधां ततः समभितोषयेत् स्वगुरुम् एवं होमं विधाय स्वगुरुं तोषयेत् दक्षिणादिभिः तदनन्तरं लक्षत्रयं जप्त्वा कुण्डे अर्धेन्दु सदृशे कुण्डे लक्षत्रयं जप्त्वा त्रिलक्षं जप्त्वा हुनेदम्भोरुहैः जातिकुसुमैश्च यवैरभिः अम्भोरुहैः जातिकुसुमैः और कमलपुष्पैः यवैः यवेभ्यः होमं कुर्यात् दशांशं वैष्णवे वर्णौ वैष्णववन्निः विधिवत् तस्य वन्नेः अमुक नाम करोमि तत्र वैष्णववन्निति नाम वन्यसंस्कारादिसमये अस्य जातकर्मादि अग्नेराधानं विधाय तदनन्तरं गर्भाधानादिसंस्काराणि इदानीं क्रियन्ते तदानीं तस्य वन्नेः वैष्णववन्नि इति नाम कुर्यात् दशांशं वैष्णवे वन्नौ हुनेत ब्राह्मणाश्चैव तदनन्तरं ब्राह्मणान् भोजनदक्षिणा इत्यादिभिः सन्तोष्य तोषयेत् अम्भोधारा सदा भिन्ने शीतौ संसिद्धयोखिला यथाम्भो निगमायान्ति तथा यान्ति निरन्तरं एवं यथा अम्भोधाराः जलधाराः सेतुभिन्ना जलधाराः यथा अम्भोनिधिं समुद्रं प्राप्नुवन्ति तथैव मन्त्रिणः कृतकृत्यत्वं काङ्क्षमाणा पुनः पुनः वैष्णवे काङ्क्षमाणा मन्त्रिणः कृतकृत्यत्वं पुनः पुनः काङ्क्षमाणाः मन्त्रिणः कृतकृत्यत्वं माया कथं यतो हि सर्वेपि मन्त्राः भवन्ति अहमर्थप्रतिपादकाः अहमर्थप्रतिपादकत्वेन आत्मविश्रान्तिः सर्वेषामेव मन्त्राणाम् अवान्तर यद्यपि अवान्तरकामनया मन्त्राणाम् अनुष्ठानं विहितं तथापि सर्वेपि मन्त्राः कृतकृत्यत्वं काङ्क्षमाणा पुनः पुनः येषां कृतकृत्यत्वं एव तत्र मुख्यं भवति कृतकृत्यत्वस्थानीये समुद्रे तत्तत्कामनया अनुष्ठितानां मन्त्राणां पर्यवसानं भवति इत्यस्य अभिप्रायः पञ्चत्रिंशत्तमस्य अभिप्रायः पीठे तु वैष्णवे नित्यं पूजयेत् पुरुषोत्तमं पीठं कमलं निर्माय तस्य कमलस्य कर्णिकायां वैष्णवपीठं निर्माय तस्मिन् पुरुषोत्तमं योजयेत् पूजयेत् अङ्गानि कर्णिकायां पुरुषोत्तम वासुदेव संकर्षण प्रत्युम्न इत्यादीनां यद्वा अङ्गानि हृदयशिरा शिखा कवचनेत्रास्त्र इत्यादि अङ्गानि कर्णिकायां पूजयेत् अग्न्यादिदलेषु चाष्टलक्ष्म्याः अग्न्यादिदलेषु लक्ष्म्याः अष्टलक्ष्मीनाम् अर्थात् लक्ष्मी सरस्वती रतिः कीर्तिः कान्तिः तुष्टिः पुष्टिः एतासाम् अष्टानाम् अष्टदलेषु पूजनं कुर्यात् ताष्टस्युर्लसरप्रीकीका तु वाद्या अस्य संकेत दिक् वर्तते कथं लसर किं वर्तते भवि लसरप्री एवं अस्य शक्तीनाम् अष्टलक्ष्मीनां संकेतः अत्र कूटाक्षरं वर्तते लसरप्रीकी कातुप्वा नहीं सरस्वती लकारः लक्ष्मी सकारः सरस्वती अकारः रति ककारः कीर्तिः प्रीकारः प्रीति कीकारः काकारः काक्ति प्रीकारः प्रीतिः कीर्तिः कान्तिः तुष्टिः पुष्टिः लसरप्रीः कातुप्वा कातुपु लसरप्रीकी कातुपु इति भवति अष्टलक्ष्मीनाम् अविधानम् दरचक्रगदा मुसलाः पूर्वाद्याशासु चाथकोणेषु वन्यादिषु शाण्डखड्गाङ्कुशपाशादिशाधिपा पूज्याः स्पष्टम् अङ्गायतां वर्णानि मदविवशा शक्तयोष्टलक्ष्म्याख्या चामरहस्ता सर्वा स्वलङ्कृताश्चाथ सुन्दर्यः योर्जयेत् सकृदप्येवं पुरुषः पुरुषोत्तमं
प्राप्य राज्येप्सितां लक्ष्मीं प्राप्नोत्यमरवन्दिताम्। एकवारमपि य एवम् अष्टलक्ष्मीभिः चामरहस्ताभिः अलङ्कृताभिः सुन्दरीभिः ये लासारा इत्यादि अभिरक्षिताः लक्ष्मी सरस्वती रतिः प्रीतिः कान्तिकीर्तिः कान्तिः पुष्टिः तुष्टिः तुष्टिः पुष्टिः आभिः परिवृतं भगवन्तं पुरुषोत्तमं यः सकल एकवारम् अपि यः अर्चयेत् तस्य स राज्येप्सितां लक्ष्मीं प्राप्नोति। राज्येप्सिता लक्ष्मी अमरवन्दिता अपि राज्येप्सिता राज्यलक्ष्मी भवति। तो इन्द्रादयः असुरेभ्यः स्वर्गात् निष्कासिताः राज्यलक्ष्मीम् इच्छन्ति। दुर्भगो वसुसहस्रहुतेन स्यादतीव सुभगश्च मनोज्ञः। दौर्भाग्यं यस्य भाग्यं न फलति सर्वत्र तत्कल्पापि तस्य साफल्यं न भवति। तादृशः दुर्भगः तत्र दुर्भगः पुरा ये अस्मिन् तु किं नाम श्री नित्याषोडशे कारणमे दुर्भगः लोककरहिता इति मन्यते इति प्रोक्तं। किन्तु दुर्भगः भाग्यादिरहितः भाग्यहीनः नष्टसहस्राहुतिं दत्वा दद्यात् चेत् अतीव सुभगः मनोज्ञः भवति दीप्तिमान् अतीव तस्य कान्तिः भवति प्रभवतैलवरेण व्याधिमोक्षणपरस्तु तथैव प्रभवतै तत् तैलादिभ्यः मत् प्रभवतैलवरेण माधि दीप्तिमत् प्रभव तैलवरेण दीप्तिमत् कश्चित् तैलविशेषः भवति। दीप्तिमत् तैलः सूर्यमुखी तैल। सूर्यमुखी अस्य संस्कृतपर्यायः दीप्तिमत्। तस्य तैलेन यदि 8,000 दद्यात् तस्य स अतीव सुभगः मनोज्ञः व्याधिभ्यः विनिर्मुक्तः जायते। श्रीफलेन श्रीफलं बिल्वफलम् अपि भवति। बिल्वफलम् एव श्रीफलं। तेन कमलैर्वा अकिञ्चनोऽपि रविसहस्रतो असौ स्याद्धनादिव समो युतसंख्यः जप्तुराधिरुपयाति विनाशम्। एवं यः जपादशनिरतः आधि यथा व्याधिः भवति शरीरे तथैव मनसि भवति आधि। तस्य आधयः नश्यन्ति। अग्रे पठ्यतां भोबीजी यां प्रमदामभिकाङ्क्षति तस्या नामयुतं प्रजपेत् मनोवेतम्। अक्षम् अहवलने ततः प्रमपावतमेतिं तत्र विचारः हयारिकुसुमैः हरिं समुविपूज्य चाष्टोत्तरं सहस्रमपि जुहुवता शशिभो प्रसूने शुभै भवन्त्यवशगा नृपा त्रिदशभिर्दिनैः किङ्करा परैर्हृतघनः तथा कटुभवेन तैलेन वा समिद्भिरथबोधिर्जदशरशतं तथाष्टोत्तरं त्रिमासमथवा जपेदत्ततं तथा नित्यसा स एव पुनरेत्य तद्वसु समाहितं मन्त्रं मन्त्रिणं प्रणम्य पुनरर्पयेत् समभितोष्य चोपायनैः राजेशचाष्टोत्तरशतं जपत्वा शत्रुगृहे खगेद् हयारिकुसुमं वापि पक्षे शुक्ले कृते क्रमात् शुक्लं रक्तं वेष्टितं च केशैश्चाटन कृदीपोः नित्यं नेत्रसमिद्धिस्तु च अष्टोत्तरसहस्रकं षण्मासं ततस्तेजोवत्या तैलं सहस्रकं जुह्वतो म्रियते शत्रुद्वेष्टा मासचतुष्टया। गोपनं मारणं मारणप्रयोगः अस्य पुरुषोत्तममन्त्रस्य मारणप्रयोगः लिखितः। तदनन्तरं देवतादर्शनम्। अनेन विधिना वातस्तम्भनं स्यात् तथैव च अनेनैव दुर्वा आज्यसिक्तदुर्वादलैर्होमेन स्तम्भनं भवति। पयोव्रतोर्चा तत्परश्च त्रिमासम् अङ्कोलघृतं सहस्रम्। त्रिमासपर्यन्तं पयोव्रतम् आचरन् केवलम् अर्चा जपो तत्परः त्रिमासपर्यन्तं दुग्धमात्रं पीत्वा यदि अङ्कोल इति वृक्षस्य घृतम् अङ्कोल इत्यस्य घृतेन अष्टोत्तर सहस्र आहुतिः प्रतिदिनं दद्यात् अग्रेपि सदैव कुर्यात्। मध्याह्नसमये तेन
एका गुलिका प्राप्यते। एका सूर्यवह्नेः प्राप्ते मध्ये दिवसस्य वह्ने पार्श्वे शशाङ्कप्रतिमा सुदीप्ता सन्दृश्यते वै गुलिका सफा सहस्रनष्टोत्तरमेव वन्। सा एका गुलिका तेन प्राप्यते। गुलिका गोली इति नामधेयः तेन प्राप्यते। प्रतिमन्त्रं च ततो प्रतिमन्त्रे च त्वां वहतो गुलिका। एकमन्त्रपूर्वकं तां गुलिकां हस्ते या शिरसि वा धारणं कृत्वा तां गुलिकां मरैरपि दर्शनमस्य भवेत्। यदि शिरसि तस्य धारणं कृत्वा हस्तेन वा धारयन् मन्त्रजपं करोति तस्य देवतानां दर्शनं भवति। यः सिद्धिरथास्य भवत्यखिला देवतानां दर्शनं भवति। सिद्धयः प्राप्यन्ते। बडवामुख पुष्करयानमुख बडवामुख ये पुष्करयाने देवतानां बडवामुखः येषां मुखात् अग्निर्गच्छति तादृशानां देवतानां अनेन देवतानां दर्शनं प्राप्यते। और सिद्ध मुनीन्द्र यक्ष विद्याधर गंधर्व महा अप्सर उरग महानाग इत्यादिभ्यः यः अनेन गुडिका इति गुडिकां सम्प्राप्य मध्याह्नकाले वह्नि इत्यस्य पार्श्वे शशाङ्क यथा चन्द्रमण्डलं भवति तादृशी एका गुटिका तेन साधकेन प्राप्यते। तां गुटिकां वहन् ग्रीवायां कण्ठे शिरसि हस्तेन वा तां धारयन् अमरैरपि तस्य देवतानां दर्शनं भवति तस्य गुटिकायाः प्रभावे। तो सिद्ध मुनीन्द्र यक्ष विद्याधर इत्यादयः अपि अस्य पुरुषोत्तमस्य भगवतः विष्णोः विधानं यदि तावता अस्मिन् ग्रन्थे लिखिताः तं सेवितुम् इच्छन्ति इति जपहुत पूजा ध्यानकै श्रीधरं यो भजति जो समगिर्यां संपद ऐश्वर्य लक्ष्मीम् अधरकृत विपक्षा प्राप्य लोकैकवन्द्यो व्रजनिपदमनन्तं लोकवन्द्यस्य विष्णोः। एवं श्रीधरस्य भगवतः अस्य मन्त्रस्य अनुष्ठानेन ये द्विप्रकारः भवति। अत्र उपरि भवति श्रीधर विद्या। श्रीधरः भगवान् पुरुषोत्तमः। अग्रे चतुर्विंशतितमे पटले भविष्यति श्रीकरः उत्तिष्ठ श्रीकरः अस्य मन्त्रस्य अनुष्ठानविधानम् अग्रिमे पटले भविष्यति। एवं जप पूजा ध्यान इत्यादिभिः श्रीधरं भजति स सम्पद ऐश्वर्यलक्ष्मीम् अवाप्य लोकैकवन्द्यः भूत्वा सर्वलोकेषु वन्दितः सन् अनन्तपदं प्राप्नोति। अनन्तपदं किं लोकवन्द्यस्य विष्णोः अनन्तपदं प्राप्नोति इति प्रपञ्चसारे त्रयोविंशपटलः। उत्तिष्ठ श्रीकर इति विद्यां श्वः अध्येष्यामः। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थाय नारायण। अच्छा रम्यन्ति स्वामी जी। ये रामकलाई जी ने संप्रकाश हाँ रामसलाई महोदय मोदी से है वार्ता न जाता कदाचित् गृहं प्रति। अच्छा गच्छन्नासु जी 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 अपना好，我来。